देवीनारायणीयम् दशकम् 26 सुरथकथा। राजा पुरासीत् सुरथाभिधानः स्वारोचिषे चैत्रकुलावतंसः मन्वन्तरे सत्यरतो वदान्यः सम्यक् प्रजापालनमात्रनिष्ठः वीरोऽपि दैवात् समरे सकोला विध्वंसिभिः शत्रुबलैर्जितः सन् त्यक्त्वा स्वराज्यम् वनमेत्य शान्तम् सुमेधसं प्राप मुनिम् शरण्यम् तपोवनम् निर्भयमावसन्द्रुम् छायाश्रितः शीतलवातपृत्तः स एकदा राज्यगृहादिचिन्ता पर्याकुलः कञ्चिदपश्यदार्तम् राजा तमूचे सुरतोऽस्मि नाम्ना जितोरिभिर्भ्रष्टविभूतिजालः गृहादिचिन्ता मतितान्तरङ्गः कुतोऽसि कस्त्वं वद मां समस्तम् श्रुत्वेति स प्रत्यवदत्समाधि नामास्मि वैश्यो हृतसर्पवित्तः पत्नी सुताद्यै स्वगृहान् निरस्तः तथापि सोत्कण्ठम् इमा स्मरामि अनेन साकं सुरथो विनीतो मुनिम् प्रणम्याह समाधिनामा गृहान् निरस्तोऽपि गृहादिचिन्ताम् करोति सोत्कण्ठमयम् महर्षे ब्रह्मैव सत्यम् परमद्वितीयम् मिथ्या जगत् सर्वमिदं च जाने तथापि मां वा दत एव राज्य गृहादिचिन्ता वदतस्य हेतुम् ऊचे तपस्वी शृणु भूपमाया सर्वस्य हेतु सगुणा गुणासा बन्धम् च मोक्षम् च करोति सैव सर्वेऽपि माया वशगा भवन्ति ज्ञानम् हरेरस्ति विधेश्च किन्तु क्वचित् कदाचिन्मिलितौ मिथस्तौ विमोहितौ कस्त्वमरेणुकस्त्वम् एवम् विवादम् किल चक्रतु स्म ज्ञानम् द्विदैकम् त्वपरोक्षमन्यत् परोक्षमप्येतदवेहि राजन् आद्यम् महेश्या कृपया विरक्त्या भक्त्या महत्सङ्गमतश्च लभ्यम् स एतदाप्नोति स सर्वमुक्तो द्वेषश्च रागश्च न तस्य भूप ज्ञानम् द्वितीयम् खलु शास्त्रवाक्य विचारतो बुद्धिमतैव लभ्यम् क्षमादिहीनो न च शास्त्रवाक्य विचारमात्रेण विमुक्तिमेति दिव्या कटाक्षैर्लभते च भुक्तिम् मुक्तिम् च सा केवलभक्तिगम्या सम्पूज्यताम् साकमनेन दुर्गाम् कृत्वा प्रसन्नाम् स्वहितम् लभस्व श्रुत्वा मुनेर्वाक्यमुभौ महेशी त्वाम् पूजयामास तुरिद्धभक्त्या वर्षद्वयान्ते भवतीम् समीक्ष्य स्वप्ने सतोषावपि तावतृप्तौ तिदृक्षया जाग्रति चापि भक्ता वाचेरतुर्वौ कठिनव्रतानि वर्षत्रयान्ते सुमुखीम् प्रसन्नाम् त्वाम् वीक्ष्यतौ तुष्टुवतु प्रहृष्टौ दैवात् समादेस्त्वदनुग्रहेण लब्ध्वा परम् ज्ञानमवापमुक्तिम्
भोगाविरक्त सुरथस्तु शीघ्रम् निष्कण्ठकम् राज्यमवाप भूयः मन्वन्तरे भूपतिरष्टमे सावर्णिनामा च मनुर्बभूव त्वम् भुक्तिकामाय ददासि भोगम् मुमुक्षवे संस्मृतिमोचनम् च किञ्चिन्न पृच्छामि परम् विमूढो नमामि ते पादसरोजयुग्मम् श्रीमात्रे नमः।